परा प्रत्यक्चितीरूपा पश्यन्ती परदेवता। मध्यमा वैकरी रूपा भक्तमानसहंसिका। कामेश्वरप्राणनाडी कृतज्ञा कामपूजिता। शृङ्गाररससम्पूर्णा जया जालन्धरस्थिता। ओड्याणपीठनिलया बिन्दुमण्डलवासिनी। रहोयागक्रमाराध्या रहस्तर्पणतर्पिता। सद्यप्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता। षडङ्गदेवतायुक्ता षाड्गुण्यपरिपूरिता। नित्यक्लिन्ना निरुपमा निर्वाणसुखदायिनी। नित्या षोडशिकारूपा श्रीकण्ठार्धशरीरिणी। प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी। मूलप्रकृतिरव्यक्ता व्यक्ता व्यक्तस्वरूपिणी। व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी। महाकामेशनयनकुमुदाह्लादकौमुदी। भक्तहार्दतमोभेदभानुमद्भानुसन्ततिः। शिवदूती शिवाराध्या शिवमूर्तिः शिवङ्करी। शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता। अप्रमेया स्वप्रकाशा मनोवाचामगोचरा। चिचक्तिश्चेतनारूपा जडशक्तिर्जडात्मिका। गायत्री व्याहृतिः सन्ध्या द्विजवृन्दनिषेविता। तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता। निस्सीममहिमा नित्ययौवना मदशालिनी। मदघूर्णितरक्ताक्षी मदपाटलगण्डभूः। चन्दनद्रवदिग्धाङ्गी चाम्पेयकुसुमप्रिया। कुशला कोमलाकारा कुरुकुल्लाकुलेश्वरी। कुलकुण्डालया कौलमार्गतत्परसेविता। कुमारगणनाथाम्बा तुष्टिपुष्टिर्मतिर्धृतिः। शान्तिस्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी। तेजोवती त्रिनयना लोलाक्षी कामरूपिणी। मालिनी हंसिनी माता मलयाचलवासिनी। सुमुखी नलिनी शुभ्रूशोभना सुरनायिका। कालकण्ठी कान्तिमती क्षोभिणी सूक्ष्मरूपिणी। वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता। सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी। विशुद्धिचक्रनिलया रक्तवर्णा त्रिलोचना। खट्वाङ्गादिप्रहरणा वदनैकसमन्विता। पायसान्नप्रिया त्वक्स्था पशुलोकभयङ्करी। अमृतादिमहाशक्तिः संवृता डाकिनीश्वरी। अनाहताब्जनिलया श्यामा भावदनद्वया। दंश्रोज्ज्वलाक्षमालादिधरा रुधिरसंस्थिता।